अश्वदस्वामृष्ट्यं भवाजस्वगन्धते। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भवं विश्वन्नारायणं देवमक्षरं परमं पदं विश्वतः परमां नित्यं विश्वन्नारायणगं हरिं विश्वमेवेदं पुरुषद्मवजीवति पदं विश्वस्यात्मेश्वरगुं शाश्वतगुं सोमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरं ब्रह्मा तत्त्वन्नारायणपरः नारायणपरो ध्याता ध्यानं नारायणपरः यच्च किञ्चिज्जगत्सर्वं दृश्यते श्रूयते वा अन्तर्बहिस्तत्सर्वं व्याप्यन्नारायणस्ततः अनन्तं वेगं समुद्रेन्तं विश्वशम्भवं पद्मकोशप्रतीकासकं हृदयं व्याप्य धूमकम् अधो निष्ठावतस्यान्तेनाभ्यावतिष्ठते ज्वालमालाकुलं भाते विश्वस्याहितनं महतो सन्ततकं शिलापिस्तलं वत्याघोषसन्निभं तस्यान्तेषु सर्वं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्येष्वाच्यदुष्टितामगः स्वकृष्टारामाजामतिरक्किभिः एते गुरे मधुस्यायी सन्तापैते सन्देहा मा वादनमस्तकः तस्य मध्ये वन्यशिखानियोऽर्था विपस्थितः नेलतो यदमुज्जस्ताधुल्लेकेव भासुरः नीवार्सुकवत्तन्वे वेदा वासट्टरूपमा तस्य आसुकाया मध्यवर्मा आत्मा व्यवस्थितः सब्रह्म सदृश्येन्दुसोक्षपरमस्वराढ राजाधिराजाय वसह्यधाहिने नमो वैन्वै श्रवणाय कुर्महे तमेमान् कामकामाय मक्षं कामेश्वरो वै ईश्वरमनो ददातु कुबेराय वैश्यूनाय महाराजाय नमः। ॐ तद्ब्रह्म ॐ तद्वायुः ॐ तदात्मा ॐ तत्सच्छं ॐ तत्सर्वम् ॐ तत्परो नमः। अन्तस्तर्तभूतेषु ग्रहायां विश्वमूर्तिषु तम्यग्ध्यष्टं वृत्कारस्थं ब्रह्मस्थं विष्णुस्थं रुद्रस्थं प्रजापतिः सन्तदापो ज्योतिरसोऽमृतं ब्रह्मावोद्भवस्वरावो ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्मणाधिपतिब्रह्मस्तमे सदाशिवम् अकुद्भयाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। सुमखस्येकदन्तश्च कपिलो गजकर्णिकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्घनादिक्षपालचन्द्रो गजाननः वक्रतुण्डो शर्पकर्णो हेरम्बोस्कन्दपूर्वजः षोडशैतानि नामानि यः पुटे क्षणयादवे विद्यारम्भे वाहे च प्रवेशे नग्नमेतद् सङ्ग्रामे सर्वकार्येषु विघ्नस्य नाशायते। ॐ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः श्रीवरसिद्धिविनायकसङ्कटहरगणपतिदेवताभ्यो नमः। इति अर्घ्योदकां समर्पयामि। त्वां लक्ष्मीं क्षीरसमुद्रसदयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेवतां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षत्वां कुटुम्बनेश्वरशिरा वन्दे मुकुन्दप्रियां शुद्धलक्ष्यमोक्षलक्ष्मी श्रीलक्ष्मी सरस्वती श्रीर्लक्ष्यलक्ष्यासन्नामो सर्वदा पराङ्कुशोपासनवीतिमुद्रां क्रैवलासनस्तां तारार्कोटशिखरेश्वरीं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते। महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। श्रीसङ्कटहरगणपतिदेवताभ्यो नमः। द्वादकस्थानं समर्पयामि। स्थानान्तर्मुखे सिद्ध आचमन्यं समर्पयामि। नमस्कुरामि। नमो पार्वती सुतये हर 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 महादेव। श्रीवरसिद्धिविनायकस्वामिदेवताभ्यो नमः। सङ्कटहरगणपतिदेवताभ्यो नमः। सिद्धार्थकस्थानं समर्पयामि। स्थानानान्तरे मुखे सिद्ध आचमन्यं समर्पयामि। नमस्कुरामि। नमो पार्वती सुतये हर हर महादेव। सुमखस्येकदन्तश्च कपिलो गजकर्णिकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्घनादिक्षपालचन्द्रो गजाननः वक्रतुण्डो शर्पकर्णो हेरम्बोस्कन्दपूर्वजः षोडशैतानि नामानि यः पुटे क्षणयादिभिः विद्यारम्भे वाहे च प्रवेशे निघ्नमेतद् सङ्ग्रामे।